श्री कुलदेवता संकटमोचन स्तोत्रम्। कुलदेवो जगदाधारः कुलरक्षार्थ तत्परः भक्तानां संकटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थ तत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थ तत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां। कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयं। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयं। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयं। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते। कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः। धर्मसंरक्षणार्थाय पालयस्व ममान्वयं। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ति कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयं। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ति कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयं। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ति कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च। ग्रहबाधां तथैव च। स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः। धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः। भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च। स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः। धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः। भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च। स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः। धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः। भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः। धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः। भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः। धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः। भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः। धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु। सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु। सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। कुलदेवो जगदाधारः कुलरक्षार्थतत्परः भक्तानां सङ्कटं हन्तुं सदा तिष्ठतु मे गृहे। कुलपीडां कुलदोषं च ग्रहबाधां तथैव च स्वनामस्मरणादेव नाशय त्वं नमोऽस्तु ते। आद्यदेव नमस्तुभ्यं कुलमार्गप्रदर्शकः धर्मसंरक्षणार्थाय पालयस्व ममान्वयम्। दुर्भिक्षरोगसन्तापान् शत्रुभीतिं दुरात्मनां शमय त्वं महाशक्ते कुलनाथ नमोऽस्तु ते। अज्ञानतमसाविष्टं चित्तं मे विमलं कुरु सत्यव्रतपरं नित्यं कुरु देव नमोऽस्तु ते। वित्तहानिं मनस्तापं कलहं गृहविग्रहं दूरं कुरु कृपादृष्ट्या कुलदेव नमोऽस्तु ते। सन्ततिं मे सदाचारां कीर्तियुक्तां दृढां कुरु सद्भक्तिं हृदि मे देहि कुलनाथ नमोऽस्तु ते। त्वमेव शरणं नित्यं त्वमेव परमं बलं त्वमेव सङ्कटच्छेत्ता कुलदेव नमोऽस्तु ते। श्रीकुलदेवता सङ्कटमोचन स्तोत्रं श्रीकुलदेवार्पणमस्तु।